अध कीलकम् अस श्री कीलकमन्त्रस्य श्री ऋषिर्नुषु श्री महा सरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्त सते पाठाङ्गत्वेन जपे विनियोग ॐ नमः शण्डिकायै मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदि दिव्यचक्षुषे श्रिय प्राप्निमित्ताय नमः सुमार्दधारिणे सर्वमेत दिव्यानीयां मन्त्राणामभिकीलकं सोऽभिक्षेममवाप्नोति सततं जापे तत्परा सिद्ध्यन्ति तु चाटनादीनां वस्तूनि सकलान् वीयतेव एतेन सुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जपेन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाहरा कृत्वा निमन्त्रयामास सर्वमेव इदं शुभं स्तोत्रं भजन्ति कायास्तु तच्च गुप्तं चकारस समाप्तिर्न पुण्यस्य यतां यथा मन्नियन्त्रणम् सोऽभिक्षेममवाप्नोति सर्वमेवं न संशय कृष्णायां वा चतुर्दश्याम् वा समाहित ददाति प्रतिगृह्णाति नान्येतैषा प्रसीदति इत्थमरूपेण कीलेन महादेवेन कीलकं योनिष्कीलां विधायेनां नित्यं जपति संसुडा स सिद्धः स गणः सोऽपि गन्धर्वो जायते नर न चैवापटत्तटस्तस्य वयं क्वापि यजायते नाम मृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीद न कुर्वाणो विनश्यते ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने सर्व तत्सर्वं तत्प्रसादेन तेन साप्यमिदं शुभम् शनैश्चु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यके भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदा शत्रुहानि परो मोक्ष सुयेते सा न किं जनयो निधि दिव्या कीलकस्तोत्रं सम्पूर्णम्।